श्रीचन्द्रमौले श्रीचन्द्रशेखरयतीश्वर पूज्यमाने श्रीखण्डकन्दुककृतस्वशिरोवतंसे श्रीमन्महात्रिपुरसुन्दरि सुप्रभातम्। उत्तिष्ठ तुङ्गकुलपर्वतराजकन्ये उत्तिष्ठ भक्तजनदुःखविनाशदक्षे उत्तिष्ठ सर्वजगति जननि प्रसन्ने उत्तिष्ठ हे त्रिपुरसुन्दरि सुप्रभातम्। उत्तिष्ठ राजतगिरिद्विषतो रथात्वम् उत्तिष्ठ रत्नखचितज्वलिताच्च पीठात् उत्तिष्ठ बन्धन सुखं परिधूय शम्भो उत्तिष्ठ विधित तिरस्करिणीं विपाट्य। यत्पृष्ठभागमवलम्ब्य विभाति लक्ष्मीः यस्या वसन्ति निखिला अमराश्च देहे स्नात्वा विशुद्धहृदया कपिला सवत्सा सिद्धा प्रदर्शयितुमिह नस्तव विश्वरूपम्। आकर्ण्यतेद्य मदमत्तगजेन्द्रनादः त्वं बोध्यसे प्रतिदिनं मधुरेण येन भूपालरागमुखरा मुखवाद्यवीणा भेरीध्वनिश्च कुरुते भवती प्रबुद्धा। त्वां सेवितुं विविधरत्नसुवर्णरूप्य खाद्यम्बरैः कुसुमपत्रफलैश्च भक्ताः श्रद्धान्विताः जननि विस्मृतगृह्यबन्धाः आयान्ति भारतनिवासि जनाः सवेगम्। जीवा तव सुकृतिनः श्रुतिरूपमातुः विप्राः प्रसन्नमनसो जपितार्कमन्त्राः श्रीसूक्तरुद्रचमकाद्यवधारणाय सिद्धाः महेशदयिते तव सुप्रभातम्। फालप्रकाशितिलकाङ्गसुवासिनीनां कर्पूरभद्रशिखया तव दृष्टिदोषम् गोष्ठी विभाति परिहर्तुमनन्यभावा हे देवि पङ्क्तिशय्यं तव सुप्रभातम्। उग्रः सहस्रकिरणोऽपि करं समर्प्य त्वत्वेजसः पुरत एष विलज्जितः सन् रक्तस्तनामुदयमेत्यगपृष्ठलीनः पद्मं त्वदास्य सहजं कुरुते प्रसन्नम्। नृत्यन्ति बर्हनिवहं शिखिनः प्रसार्य गायन्ति पञ्चमगतेन पिकाः स्वरेण आस्ते तरङ्गतति वाद्यमृदङ्गनादः तौर्यत्रिकं शुभमकृतिममस्तु तुभ्यम्। सन्तापपापहरणे त्वयि दीक्षिताया सन्तापहारि शशिपापहरापगाभ्याम् कुत्रापि धूर्जटि जटाविपिने निलीनं छिन्नासरिक्षयमुपैति विधुश्च वक्रः। भुक्त्वा कुचेलपृथुकं ननु गोपबालः आकर्ण्यते व्यरचयत् सुहृदं कुबेरम्। व्याजस्य नास्ति तव रिक्त जनादपेक्षा निर्व्याजमेव करुणां नमते तनोषि। प्राप्नोति वृद्धिमतुलां पुरुषः कटाक्षैः द्वन्द्वी ध्रुवं क्षयमुपैति न चात्र शङ्का। मित्रस्तवोषसि पदं परिसेव्य वृद्धः चन्द्रस्त्वदीय मुखशत्रुतया विनष्टः। सृष्टिस्थितिप्रलयसाक्षिणि विश्वमातः स्वर्गापवर्गफलदायनि शम्भुकान्ते। श्रुत्यन्तखेलिनि विपक्षकठोरवज्रे भद्रे प्रसन्नहृदये तव सुप्रभातम्। मातस्वरूपमनिशं हृदि पश्यतां ते को वा न सिद्ध्यति मनश्चिरकाङ्क्षितार्थः। सिद्धन्ति हन्त धरणीधनधान्यधाम धीधेनुधैर्यधृतयः सकला पुमार्था। श्रीसेव्यपादकमलेश्रितचन्द्रमौले श्रीचन्द्रशेखरयतीश्वरपूज्यमाने श्रीखण्डकन्दुककृतस्वशिरोवतंसे श्रीमन्महात्रिपुरसुन्दरि सुप्रभातम्। उत्तिष्ठ तुङ्गकुलपर्वतराजकन्ये उत्तिष्ठ भक्तजनदुःखविनाशदक्षे उत्तिष्ठ सर्वजगति जननि प्रसन्ने उत्तिष्ठ हे त्रिपुरसुन्दरि सुप्रभातम्। उत्तिष्ठ राजतगिरिद्विषतो रथात्वम् उत्तिष्ठ रत्नखचितज्वलिताच्च पीठात् उत्तिष्ठ बन्धन सुखं परिधूय शम्भो उत्तिष्ठ विघ्नित तिरस्करिणीं विपाट्य। यत्पृष्ठभागमवलम्ब्य विभाति लक्ष्मीः यस्या वसन्ति निखिला अमराश्च देहे। स्नात्वा विशुद्धहृदया कपिला सवत्सा सिद्धा प्रदर्शयितुमिह नस्तव विश्वरूपम्। आकर्ण्यतेद्य मदमत्तगजेन्द्रनादः त्वं बोध्यसे प्रतिदिनं मधुरेण येन। भूपालरागमुखरा मुखवाद्यवीणा भेरीध्वनिश्च कुरुते भवती प्रबुद्धा। त्वां सेवितुं विविधरत्नसुवर्णरूप्य खाद्यम्बरैः कुसुमपत्रफलैश्च भक्ताः श्रद्धान्विताः जननि विस्मृतगृह्यबन्धाः आयान्ति भारतनिवासि जनाः सवेगम्। जीवातवः सुकृतिनः श्रुतिरूपमातुः विप्राः प्रसन्नमनसो जपितार्कमन्त्राः श्रीसूक्तरुद्रचमकाद्यवधारणाय सिद्धाः महेश दयिते तव सुप्रभातम्। फालप्रकाशितिलकाङ्गसुवासिनीनां कर्पूरभद्रशिखया तव दृष्टिदोषम् गोष्ठी विभाति परिहर्तुमनन्यभावा। हे देवि पङ्क्तिशय्यं तव सुप्रभातम्। उग्रः सहस्रकिरणोऽपि करं समर्प्य त्वत्त्वेजसः पुरत एष विलज्जितः सन् रक्तस्तनामुदयमेत्यगपृष्ठलीनः पद्मं त्वदास्य सहजं कुरुते प्रसन्नम्। नृत्यन्ति बर्हनिवहं शिखिनः प्रसार्य गायन्ति पञ्चमगतेन पिकास्वरेण आस्ते तरङ्गतति वाद्यमृदङ्गनादः तौर्यत्रिकं शुभमकृतिममस्तु तुभ्यम्। सन्तापपापहरणे त्वयि दीक्षिताया सन्तापहारि शशिपापहरापगाभ्यां कुत्रापि धूर्जटि जटाविपिने निलीनं छिन्नासरिक्षयमुपैति विधुश्च वक्रः। भुक्त्वा कुचेलपृथुकं ननु गोपबालः आकर्ण्यते व्यरचयत् सुहृदं कुबेरम्। व्याजस्य नास्ति तव रिक्त जनादपेक्षा निर्व्याजमेव करुणां नमते तनोषि। प्राप्नोति वृद्धिमतुलां पुरुषः कटाक्षैः द्वन्द्वी ध्रुवं क्षयमुपैति न चात्र शङ्का। मित्रस्तवोषसि पदं परिसेव्य वृद्धः चन्द्रस्त्वदीय मुखशत्रुतया विनष्टः। सृष्टिस्थितिप्रलयसाक्षिणि विश्वमातः स्वर्गापवर्गफलदाय निशम्भुकान्ते श्रुत्यन्तखेलिनि विपक्षकठोरवज्रे भद्रे प्रसन्नहृदये तव सुप्रभातम्। मातस्वरूपमनिशं हृदि पश्यतां ते को वा न सिद्ध्यति मनश्चिरकाङ्क्षितार्थः। सिद्धन्ति हन्त धरणीधनधान्यधाम धीधेनुधैर्यधृतयः सकला पुमार्था।